कोसलाधीश्वरं सूर्यवंसोद्भवं विष्णुरूपान्तरं धर्मसंस्थापकं मेदिनीपालकं चक्रवर्तीश्वरं दुष्टसंहारकं शिष्टसंरक्षकम् नीलदेहोन्नतं रूपसम्मोहकं भूषणाभूषितं विश्वविश्वंभरं चाणकीवल्लभं मारुतिसन्नुतं लक्ष्मणासङ्गतं रामदेवं भजे कौसिकोद्बोधितं दिव्यशस्त्रार्जितं दण्डकाकाननं ताटकीसूदनं यागसंरक्षकौ पाणिसीताग्रहौ चागसिंहासनं वासकानान्तरम् तीरभद्राचलम् पर्णसालाश्रमं वाससीतानुजं वालिवीरातकं मार्गवारानिधिं यानलङ्कापुरं रामदेवं भजे वैरिवीराङ्गलं चण्डभानुज्वलं भीष्मयुद्धो धृतं शत्रुभीतावहम् लङ्कभूमीश्वरं दानवाग्रेसरं ब्रह्मवं सोद्भवं धैर्यदर्पोद्भटम् रावणाख्यासुरं कण्ठविच्छेदनं मायमयी रावणं कुम्भकर्णान्तकं दयचसेनान्तकं शान्तिसंस्थापकम् जानकी संगम रामदेव भजे ये कत्व्रत स्वर्णसीयुत हस्वेधाधर जैत्रयात्राजि पालना दक्षक धारणीरक्षक मानवोधारक वेद गाननीराजनं त्यागरामार्चितं रम्य रामायणं गाधीरोन्नतं मारुतिलक्ष्मणौ सोदरसंयुतं सिंहपीठस्थितं सीतरामं भजे रामबाणायुधं लोकसंरक्षकं रामपादोदकं पापपीडान्तकं रामनारायणो सर्वसंपूजितं रामपादश्रहो भक्तरक्षाकरम् रामसं दर्शनं वाञ्छिताधप्रदं रामनामामृतं भक्तकोटिप्रियं रामसंकीर्तनो नीचपारायणो सुन्दरं सुनृतं रामदेवौ भजे सुन्दरं सुनृतं रामदेवौ भजे सुन्दरं सुनृतं रामदेवं भजे रामदेवं भजे